हरिः ओम्। Shri Gurubhyo Namaha. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 40 श्लोका 7। समधिरुह्य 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 तत् अङ्कं तत् अङ्कं तदङ्कं तदङ्कं तदङ्कम् अशङ्कितः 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 समधिरुह्य तदङ्कम् अशङ्कितः समधिरुह्य तदङ्कमशङ्कितः समधिरुह्य तदङ्गमशङ्कितः। त्वम् अथ बालकलोपनरोषितः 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 त्वमथ बालकलोपनरोषितः त्वमथ बालकलोपनरोषितः त्वमथ बालकलोपनरोषितः समधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः समधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः समधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः। महत् इव आम्रफलं महत् इव आम्रफलं महदिवाम्रफलं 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 कुचमण्डलं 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 महदिवाम्रफलं कुचमण्डलं महदिवाम्रफलं कुचमण्डलं महदिवाम्रफलं कुचमण्डलं। प्रति चुचूषिथ प्रति चुचूषिथ प्रति चुचूषिथ दुर्विषदूषितं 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 प्रति चुचूषिथ दुर्विषदूषितं प्रति चुचूषिथ दुर्विषदूषितं प्रति चुचूषिथ दुर्विषदूषितं प्रति चुचूषिथ दुर्विषदूषितं। महदिवाम्रफलं कुचमण्डलं प्रति चुचूषिथ दुर्विषदूषितं महदिवाम्रफलं कुचमण्डलं प्रति चुचूषिथ दुर्विषदूषितं महदिवाम्रफलं कुचमण्डलं प्रति चुचूषिथ दुर्विषदूषितं। समधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः महदिवाम्रफलं कुचमण्डलं प्रति चुचूषिथ दुर्विषदूषितं समधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः महदिवाम्रफलं कुचमण्डलं प्रति चुचूषिथ दुर्विषदूषितं समधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः महदिवाम्रफलं कुचमण्डलं प्रति चुचूषिथ दुर्विषदूषितं। समधिरुह्य तदङ्कमशङ्कितः। त्वमथ बालकलोपनरोषितः। महदिवाम्रफलं कुचमण्डलं प्रतिचुचूषिथ दुर्विषदूषितम्। समधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः। महदिवाम्रफलं कुचमण्डलं प्रतिचुचूषिथ दुर्विषदूषितम्। समधिरुह्य तदङ्कमशङ्कितः त्वमथ बालकलोपनरोषितः। महदिवाम्रफलं कुचमण्डलं प्रतिचुचूषिथ दुर्विषदूषितम्।